श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ये प्रवर्तमानस्य श्रीब्राह्मणोदिते पुरार्धे श्रीश्वेतवाराह कल्पे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तिकदेशान्तर्गतपुण्यप्रदेशे राजस्थानप्रदेशान्तर्गत शांतर पद्मेणा गोधाम महातीर्थपरिसरे आनन्दवने नववादिषष्टिसंवत्सराणां मध्ये पिङ्गलनामधेय संवत्सरे उत्तरायणे रवो ग्रीष्म ऋतौ मासानामासोत्तमे मासे आषाढमासे शुभे कृष्णे कक्षे अद्य नवम्यां महापुण्यशुभतिथौ आदित्यवासरान्वितायां रेवती नक्षत्रे अतिगण्डयोगे करकरणे मिथुनराशिस्थिते श्री सूर्य यथा यथा राशिस्थानस्थितेषु सत्सु एवं ग्रहगणगणविशेषणविशिष्टायां वेलायां महापुण्यशुभतिथौ आत्मानावरणपूर्वकं दैवी शक्तिजागरणद्वारा अमुकगोत्रः अमुकनाम्नः श्रुते स्मृतिपुराणोक्तवेदोक्तपुण्यफलप्राप्त्यर्थं निखिलगोवंशस्य संरक्षण संवर्धन सम्पोषणार्थं च अद्यः प्रातःकाले नित्यगोपूजनं सङ्कल्पम् अहं करिष्ये। ॐ जज्जाग्रतो दूरमुदैति दैवं तदोषु तथैवैति दूरङ्गमन्योदिगं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पं शिवभारावारम्। ॐ या श्री सुब्रह्मण्यं भवनेश्वरलक्ष्मी पापात्मनां कृतजयां भजे सुबुद्धिः श्रद्धापदां कुलजनास्तववासलभ्य तां त्वां न परात्मपरिपालयते विविश्वं। ॐ भूर्वाचा श्रीजगन्मात्रे देवे नमः। धारापोषणं जलं समर्पयामि अथ ध्यानम्। ॐ नमो गोभ्यः श्रीमतिभ्यः सूरभेयेभ्यैव च नमो ब्रह्मसुताभ्यश्च पवित्राभ्यो नमो नमः। भगवे ॐ गवे नमः। ध्याय ध्यानं पुष्पं समर्पयामि अथ पुष्पासनं समर्पयामि अथ गन्धाक्षतपुष्पाणि। ॐ अहिरिव भोगैः पर्वेति बाहुञ्जाया हेतुं परिवादमानस्तमं विश्वं वैनामि विद्वान् पुमान् पुमान् कुशं परिपात विश्वतः। पूर्वस श्रीजगन्मात्रे गवे नमः। गन्धाक्षतपुष्पाणि समर्पयामि अतः पादयो पाद्यं समर्पयामि। श्रीजगन्मात्रे गवे नमः। हस्तरार्घ्यं जलं समर्पयामि। ॐ भूर्वस श्रीजगन्मात्रे गवे नमः। मुखे आचमनीयं जलं समर्पयामि। सर्वाङ्गे स्नानीयं जलं समर्पयामि। ॐ भूर्वासा श्रीजगन्मात्रे गवे नमः। अङ्गपूजां कुर्युः। पूजयामि। ॐ जगन्मात्रे नमः। गुलभौ पूजयामि। ॐ पापहन्त्रे नमः। जानुनी पूजयामि। ॐ सुरभ्ये नमः। उरु पूजयामि। ॐ विष्णुपटस्थित्यै नमः। कटी पूजयामि। ॐ नन्दिन्यै नमः। उदरं पूजयामि। ॐ पञ्चकव्यप्रभृत्यै नमः। हृदयं पूजयामि। ॐ वसिष्ठपूजिताय नमः। मुखं पूजयामि। ॐ दिलीपसेविताय नमः। नासिकां पूजयामि। ॐ पृथिवीरूपधारिण्यै नमः। नेत्रे पूजयामि। ॐ जगन्पादिन्यै नमः। भ्रूमध्ये पूजयामि। ॐ कपिलाय नमः। भालं पूजयामि। ॐ यमुनाय नमः। शिरः पूजयामि। ॐ विष्णुरूपिण्यै नमः। सर्वाङ्गं पूजयामि। ॐ गवाङ्गदेवताभ्यो नमः। सर्वप्रकारान् समर्पयामि। तदर्थे गन्धाक्षतपुष्पाणि समर्पयामि। नमस्करोमि। यथा शृङ्गमूलपूजनम्। ॐ ब्रह्मविष्णुभ्यां नमः। शृङ्गमूलये ब्रह्मविष्णु आवाहयामि पूजयामि। ॐ सर्वतीर्थेभ्यो नमः। शृङ्गाग्रे सर्वतीर्थ आवाहयामि पूजयामि। ॐ महादेवाय नमः। शिरमध्ये महादेव आवाहयामि पूजयामि। ॐ गौर्यै नमः। ललाटे गौरी आवाहयामि पूजयामि। ॐ कमलासुधराभ्यां नमः। नासपुटयोः कमलासुधरौ आवाहयामि पूजयामि। ॐ अश्वेभ्यां नमः। कर्णयोरश्विनौ आवाहयामि पूजयामि। ॐ शशिभास्कराभ्यां नमः। नेत्रयोः शशिभास्करौ आवाहयामि पूजयामि। ॐ सर्ववायवे नमः। दन्तेषु सर्ववायु आवाहयामि पूजयामि। ॐ वरुणाय नमः। जिह्वायां वरुणा आवाहयामि पूजयामि। ॐ सरस्वत्यै नमः। हुङ्कारे सरस्वती आवाहयामि पूजयामि। ॐ मासभक्षाभ्यां नमः। गण्डयोर्मासभक्षौ आवाहयामि पूजयामि। ॐ सन्ध्यद्वयाय नमः। ओष्ठयोः सन्ध्यद्वय आवाहयामि पूजयामि। ॐ इन्द्राय नमः। ग्रीवाय इन्द्र आवाहयामि पूजयामि। ॐ रक्षेगणेभ्यो नमः। गलकम्बले रक्षोगण आवाहयामि पूजयामि। ॐ साध्वेभ्यो नमः। हृदये साध्य आवाहयामि पूजयामि। ॐ धर्माय नमः। जङ्घयो धर्म आवाहयामि पूजयामि। ओम गंधर्भ्यो नमः गुरमध्ये गंधर्व आवाहयामि पूजयामि। ओम पन्नगेभ्यो नमः गुराग्रेषु पन्नगा आवाहयामि पूजयामि। ओम अप्सरेभ्यो नमः गुरमूलेषु अप्सरोगण आवाहयामि पूजयामि। ओम एकादश रुद्रेभ्यो नमः पृष्ठे एकादश रुद्र आवाहयामि पूजयामि। ओम वशुभ्यो नमः सर्वसन्धिषु वशु आवाहयामि पूजयामि। ओम पितृभ्यो नमः कटिद्वय पितृ आवाहयामि पूजयामि। ओम सोमाय नमः पुच्छे सोम आवाहयामि पूजयामि। ओम द्वादशादित्येभ्यो नमः निम्नाङ्गेषु द्वादशादित्य आवाहयामि पूजयामि। ओम सूर्यरश्मिभ्यो नमः केशेषु सूर्यरश्मि आवाहयामि पूजयामि। ओम गंगायै नमः गोमूत्रे गंगा आवाहयामि पूजयामि। ओम यमुनायै नमः गोमूत्रे यमुना आवाहयामि पूजयामि। ओम लक्ष्मी नमः गोमये लक्ष्मी आवाहयामि पूजयामि। ओम सरस्वती नमः दुग्धे सरस्वती आवाहयामि पूजयामि। ओम नर्मदायै नमः दध्नि नर्मदा आवाहयामि पूजयामि। ओम वह्नये नमः घृते वह्ने आवाहयामि पूजयामि। ओम त्रयत्रिंशत्कोटिदेवेभ्यो नमः रोमेषु त्रयत्रिंशत्कोटिदेवतानां आवाहयामि पूजयामि। ओम पृथिव्यै नमः उदरे पृथिवी आवाहयामि पूजयामि। ओम चतुर्भ्यः सागरेभ्यो नमः स्तनेषु चतुरः सागर आवाहयामि पूजयामि। ओम कामधेन्वे नमः सर्वांगेषु कामधेनु आवाहयामि पूजयामि। अथ श्री सुरभ्यस्तो। ओम चंद्रमा मनसो जातचक्षोः सूर्यो जायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। दीपं दर्शयामि धूपदीपान्ते त्रिवारम् आचमनीयं जलं समर्पयामि। हस्तौ प्रक्षाल्य नैवेद्यं संस्थाप्य नैवेद्यपरिगात्रं चैव ताडिनं च खण्डनं तेन मुद्रा मा मुद्रा सर्वसिद्धे प्रकीर्तिताः। ॐ नाभ्या आसीदन्तरिक्षगोग्रेसनोर्द्योः समवर्तता प्रियां भूमृदिशाः श्रोत्रात्तथा लोकावकल्पयन्मः। ॐ अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। माता च पार्वती देवी पिता देवो महेश्वरा बान्धवा शिवभक्ताश्च स्वदेशो भुवनात्रयम्। भूषणं जलं समर्पयामि। मुखप्रज्वलार्थे जलं समर्पयामि। हस्तप्रज्वलार्थे जलं समर्पयामि। ॐ भूर्वासा श्री जगन्मात्रे गवे नमः। अथ करध्वनार्थे चन्दनं दक्षिणाद्रव्यं समर्पयामि। भूर्वासा श्री सुरभिदेव्यै नमः। अथ शङ्खध्वनित्रियुः। ते देवाभिवन्दनम्। आरोग्यार्थे आत्माभिवन्दनम्। हस्तौ प्रक्षाल्यः अथो शान्तिपाठः। पुष्पाञ्जलिः। ॐ गन्धे राजन्नामय जन्तदेवास्तान् धर्माणि प्रथमान्यासन्न एहनाथं महिमानः शतं तद्रपूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसय्यसायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यसमन्दपर्यायै स्यात् सार्वभौमः सर्वायुषान्तादात् परार्धात् पृथिव्यः समुद्रपर्यन्ताय एकराडिदे। तदप्येष श्लोको विगितो मरुतः परवेष्टारो मरुतस्यावसन्गृहे आवीक्षतस्य कामप्रेर्विश्वे देवा सभासदैति। ॐ विषवातसक्षौरोदभिषवातो मोघो विषवातो बाहोरोदभिषवातसपात सम्बाहुभ्यन्धमतिशां पातितरैर्धिया वा भूमि जनाय देव एकः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ तीक्ष्णशृङ्गाय विद्महे धर्मपादाय धीमहि तन्नो वृषभः प्रचोदयात्। ॐ जगदम्बायै विद्महे चतुष्पदायै धीमहि शानो धेनुः प्रचोदयात्। सेवन्ति कामकुलजं पटपाटलाङ्गे पुण्यागजातिकरगोलककारभूषणे विश्वं बोधयामि जगदीश्वर मे प्रसीद। नानासुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तो गृहाण परमेश्वरि गृहाण जगदीश्वरि। मन्त्रपुष्पाञ्जलिं समर्पयामि। भूर्भुवः जगन्मात्रे गवे नमः। प्रदक्षिणाम्। ॐ यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे। जय गौ माता जय गोपाल भक्तवत्सल प्रभु दीनदयाल। जय गौ माता जय गोपाल भक्तवत्सल प्रभु दीनदयाल। प्रिय गौ माता प्रिय गोपाल भक्तवत्सल प्रभु दीनदयाल। प्रिय गौ माता प्रिय गोपाल भक्तवत्सल प्रभु दीनदयाल। श्री सुरभ्यै नमः। श्री सुरभ्यै नमः। श्री सुरभ्यै नमः। श्रीकामधेनवे नमः। श्रीकामधेनवे नमः। श्रीकामधेनवे नमः। हे हृदयेश्वर हे सर्वेश्वर हे प्राणेश्वर हे परमेश्वर हे समर्थ हे करुणासागर विनती यह स्वीकार करो। भूल दिखा कर उसे मिटा कर अपना प्रेम प्रदान करो। पीर हरो हरि पीर हरो हरि गौ माता की पीर हरो। पीर हरो प्रभु पीर हरो प्रभु गौ माता की पीर हरो। पीर हरो हरि पीर हरो हरि गौ माता की पीर हरो। हे मेरे नाथ आप अपनी सुधामयी सर्वसम्राट पतित पावनी अहेतु की कृपा से सुखी प्राणियों के हृदय में त्याग का बल एवं सुखी प्राणियों के हृदय में गो सेवा का बल प्रदान करें, जिससे वे सुख दुख के बंधन से मुक्त हो। आपके पवित्र प्रेम का आस्वादन कर कृतकृत्य हो जाए। जय आनंद, जय। हरे परमानंद हरे सच्चिदा जगज्जननी श्री यज्ञेश्वरी श्री गौ माता की श्री सुरभि मैया की श्री बहुला मैया की श्री क्षेमा मैया की श्री गोरक्षक हनुमान जी महाराज की श्री गिरिराज धरण भगवान की श्री दत्तात्रेय भगवान की श्री कामधेनु शक्तिपीठ की श्री कामधेनु कोटि तीर्थ की जय। अष्टगौ माताओं की जय। श्री गोधनेश्वर महादेव की जय। श्री गोधाम अधनेरा धाम की जय। ओ धर्म की अधर्म का कार्यों में विश्व का कल्याण गौ माता की सेवा हो। सनातन वैदिक धर्म के जय। ओम नमः पार्वती पतये हर हर महादेव। जय जय श्री राधे। जय जय श्री राधे श्याम त्वमेव। एव माता च पिता त्वमेव त्वमेव बन्धुश्च सदा त्वमेव त्वमेव विद्या द्रविडं त्वमेव त्वमेव सर्वं मम देव देव। वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। पञ्चगावः समुत्पन्ना मध्यमाने महोदधौ तासां मध्ये तु यानन्दा तस्यै देव्यै नमो नमः। तस्यै धेन्वै नमो नमः। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोद्भावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमः। अनेन कृतेन पूजनेन श्री सुरभिदेव्याः प्रियन्तान् न मम। ॐ तत्सद्ब्रह्मार्पणमस्तु। ॐ श्रीचक्राय नमः। जय।